अर्जुनुवाच किं नूनां सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाक्षशव केशवम् मत्स्यं कूर्मं वारः च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तकृष्णगोपालं जपतो नास्ति पातकम् गवाकोटिप्रदानस्य स्वमेधः सतस्य च कन्यादानं सहस्राणं फलं प्राप्नोति मानवः अमायावां पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च मध्याह्ने च जप नित्यं सर्वपापै प्रमुच्यते इति श्रीकृष्ण अर्जुन संवादे श्रीविष्णुनाम श्रोतं सम्पूर्णम्। For more such videos, like, subscribe and share this channel. Thank you.